श्रीवेङ्कटेश दैते तव सुप्रभातम् तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुखचन्द्रमण्डले विधिशङ्करेन्द्रवनिताभिरचिते वृषशैलनाथ दैते दयानिधे अत्र्यादिसप्तऋषयः समुपास्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगमर्चयितुं प्रपन्नाः सद्यो विकासि समुदित्वरसागरागसौरभ्य निर्भरसरोरुहसाम्यवार्ताम् सम्यक् सुसाहसपदेषु विलेखयन्तौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये रेखामयध्वज सुधाकर शातपत्र वज्राङ्कुशाम्बुरुहकल्पकशङ्खचक्रैः भाग्यैरलङ्कृततलोपरतत्त्वचिह्नैः श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये ताम्रोदरच्युतिपराजितपद्मरागौ बाहेर्महोभिरविभूतमहेन्द्रनीलौ उद्यन्नकांसुभिरुदस्तशशाकवासौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये सप्रेमभीतिकमलाकरपल्लवाभ्यां संवाहनेऽपि सपदिक्लममादधानौ कान्ताभवान्मानसगोचरसौ कुमार्यौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये लक्ष्मीमयी तदनुरूप निजानुभावनीलादिदिव्यमहिषीकरपल्लवानाम् आरुण्यसङ्क्रमणतः किल सान्द्ररागौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये नित्यानमद्विधिशिवादिकिरीटकोटिप्रत्युक्तदीप्तनवरत्नमहाप्ररोहैः नीराजनाविधिमुदारमुपादधानौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये विष्णोः पदे परमये